वर्णाय विदताय नमो नमस्ते। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैवण्यवर्जितमिवम् आद्यमीशं वन्दे भवग्नममरा सुरसिद्धवन्द्यं वन्दे भवग्नममरा सुरसिद्धवन्द्यं। आदित्याय नवग्रहादेवताभ्यो महादेवताभ्यो स्वास्थ्यदेवताभ्यो नमः। स्वास्थ्यदेवताभ्यो नवग्रहादेवताभ्यो स्वास्थ्य लोकपालकेभ्यो भगवान् सुरक्षिते पापहारिणि पुण्यदे नमस्ते शारदवते नारायणि मनप्रिये नारायणि मनप्रिये। यत्र पद्मवनानि च वसन्ति वैष्णवाः विश्वहृदयाः यत्र तत्र सन्निहितोऽलिः। पृथ्वीमण्डलमध्यस्थाः पूर्णबोधवरानुगाः वैष्णवाः विष्णुहृदयाः